श्याम आरभते हैं। येनाक्षरसमां नाचमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनिव्रजम्। अष्टमाध्यायस्य द्वितीयपादस्य आवृत्तिं कुर्मः। आदौ those who would like to chant second pada of 8th adhyaya, kindly raise your hands. Arun Kumar Madhya. पूर्णं कण्ठस्थीकृतं वा? आं महोदय। अस्तु। प्रारभ्यतां मध्ये मध्ये पृच्छामि। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। पूर्वत्रासिद्धं न लोपसुप्स्वरसंज्ञातुक् विदुषु कृति न मुने उदातस्वरितयोर्यन स्वरितोनुदात्तस्य एकादेश पुनः तत्सूत्रम्। एकादेश उदात्तस्वरित महोदय। उदात्तस्वरित उदात्तस्वरितयोर्यनः स्वरितोनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ आसन्दीवदष्ठीवच्चक्रीवत् कक्षीवद्द्रुमन्वच्चन्मन्वती उदन्वान् उदधौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुट् नाद्घस्य कृपोरोलः चोः होढः दादे धातोर्गः वाद्रुहमुहष्णुहष्णिहां न होधः झषन्तस्य जशस्ततो धोधः षढो कस्य जषन्तस्य धोः व्हाट इज इट सूत्र महोदय? जषन्तस्य एकाचो बशो बश जषन्तस्य धोः एकाचो धदस्तथोश्च जलाञ्जशोन्ते जशस्ततो धोधः षढो कसी रथाभ्यान्निष्ठातो नः पूर्वस्य चदः संयोगादे आतो भित्तं शकलं ऋणमाधमन्ये न सत्तनिषत्तानुत्त प्रतूर्तसूर्तगोतानि छन्दसि क्विन् प्रत्ययस्य कुः न शेर्वा बहुवचने एत ईत बहुवचने वाक्यस्य टे प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराधूते च हैहे प्रयोगे हैहयोः गुरोरनृतोऽनन्त्यस्यात् अग्नीत् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचनेः निगृह्यानुयोगे च आम्रेडितं भत्सने अंगयुक्तं तिङ्गाकाङ्क्षम् ईदुतौ चिदितचोपमार्थे प्रयुज्यमाने ईदुतौ is there. If you ask the last word, I'm really getting very tough to. Idutau will come, right? Idutau. Okay, idutau. Chiti. Icha idutau. Plutavaicha idutau. Plutavaicha idutau. Ye choprahyasya dura dhute पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्युवा वचि संहितायां पूर्वत्राचि षडो न सत्तैत्त ईच् इदित्यष्टौ
इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। उत्तमं सम्यक्। श्रीविद्या, have you पूर्वत्र memorized? Wait. She has memorized, but she's not. I don't know if she's thorough because she wasn't well and some things like that. But Okay. she's memorized. Okay. Start She is now. wondering if sir will ask backwards and whether she can manage it. We'll see. Start. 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 Shrividya, Yes. start. You can start. You can start. पूर्वत्र सिद्धं न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति न मुने उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य एकादेश मतोर्बो मादुपधायाश्च मतोर्वोयवादिभ्यः झयः संज्ञायाम् आसन्दीवदष्ठीवच्चक्रीवत् कक्षीवद्द्रुमण्वत् शर्मण्वती ग्रोयङि अचिविभाषा परेश्च घिच झलोझलि ह्रस्वादङ्गात् झलां जशोन्ते झषस्ततोर्धोधः षढोः कस्सि रथाभ्यान्निष्ठातो नः पूर्वस्य चदः भाषायाम् पूर्वन्तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्ताभिपूजितयोः मोनो धातोः मोश्च ससजुषोरुः अवयाश्वेतवाः पुरोडाश्च अहन्नरोऽसुपि अम्नरोधरवरित्युभयथा छन्दसि भुवश्च शुशक्कः पचोवः क्षायोमः प्रस्न्योन्यतरस्याम् अनुपसर्गात् दोमः अदसोर्सेदादुदोमः एतईत् बहुवचने वाक्यस्य टे प्लुत उदात्तः प्रत्यभिवादे सूत्रे दूराद्धूते च हैहे प्रयोगे हैहयोः हेः वचने हेः विभाषा पृष्ठप्रतिवचने निगृह्यानुयोगे च आम्रेडितं भत्सने अङ्गयुक्तं तिङाकाङ्क्षं विचार्यमाणानाम् another तिङाकाङ्क्षं पियाशीः उपरिस्विदासीदिति च शियाशीः प्रैषेषु चियाशीः प्रैषेषु तिङाकाङ्क्षम् अनन्तस्याभिपूजितयोः अनन्त्यस्यापि प्रश्नान्ताभिपूजितयोः प्रश्नाख्यानयोः क्षिदिचित् प्लुता वै च इदुतौ एचो प्रगृह्य स्यात् दूराद्धूते पूर्वस्य इदुतौ तयोर्युवावचि संहितायाम् पूर्वत्राचि षढोर्नसत्
एतैर्चिदित्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। अस्तु उत्तमं सम्यक् उक्तम् नेक्स्ट् सम्पूर्णं भगिनि श्रीविद्या you need to practice more. Okay. नमस्कारः महोदय। नमस्कारः। स्क्रीन् अस्तु महोदय दृश्यते। पूर्वत्र सिद्धं नलोप पूर्वत्रा सिद्धम् अस्तु पूर्वत्र सिद्धं नलोप सुस्वर संज्ञादि विधिषु कृति नमूने उदात्त स्वरितयोर्यन स्वरितो अनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो अग्रे महोदय my hand raised no can't see it अग्रे महोदय अग्रे अस्ति अस्तु महोदय धन्यवादः एकादेश उदात्तनोदात्तः स्वरितो वा उदात्तेनो अनुदात्तः स्वरितो वा अनुदात्ते पदातौ नलोपः प्रतिकान्तस्य नलोप प्रातिपदिकान्तस्य न निसम्बुद्धयोः माधु so there is no visarga it is nangi sambuddhyoh nangis iti nasti nangi sambuddhyoh मातुपदायाच मथोर्वो अयवादिभ्यः जयः संज्ञायाम् आसन्दिवदिष्टिवच्चक्रीवत् कक्षीवद्रुमन्वच्चर्मन्वती उदन्वानुदतौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुठ नादघस्य ओ अस्तु महोदय क्षम्यतां नादस्य कृपोरोलः उपसर्गास्य यथौ ग्रो यडि यङि अचि विभाषा परेश्च घाम् धन्यवादः महोदय धन्यवादः एकवारं न पठामि महोदय नेत्र उपाध्याय न पठितवती उत्तमं भगिनि अभ्यासं कृत्वा आगच्छति चेत् इतोपि सम्यक् भवति धन्यवादाः अस्तु महोदय इदानीं करोमि अस्तु सञ्जालपद्मावती भगिनी अचि विभाषा परेश्च घाङ्कयोः परेश्च घाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धी च झलो झलि ह्रस्वात् अङ्गात् इट् इटि स्कोक् संयोगाद्योरन्ते च तं चोकुः होडः धातोर्घः वा द्रुहमृहष्णु हश्निहां सम्यक् वा हा द्रुहमृहष्णु हश्निहां नहोधः आहस्ता व्रश्च ब्रश्च सृज मृज यज राज ब्राजश्च शांशः एकाचो बशो भष जशन्तश्च द्वोः ददस्तथोश्च जलां जशोन्ते जशस्ततोर्धोदः धन्यवादः
धन्यवादाः। सोनिया भगिनी। नमस्कारः। नमस्कारः। षड्रोः कसि रथाभ्यां निष्ठातो नः पूर्वस्याच्चदः संयोगादेरातो धातोर्यन्वतः ल्वादिभ्यः ओदितश्च क्षियो दीर्घात् स्यो स्पर्शे अञ्चो नपादाद्ने दिवो विजिगीषायां निर्वाणो वाते शुषः कः पचो वः क्षयो मः प्रस्त्योर्न्यत्तरस्याम् अनुपसर्गात् फुल्लक्षीवकृशोल्लाखाः नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्यां नथ्याख्यापृमूर्चिमदां वितो भोगप्रत्यययोः भित्तं शकलं ऋणमाधमर्ण्ये न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि ग्विं प्रत्ययस्य कुः न शेर्वा मोनो धातोः अलम भगिनी। मोक्ष। अलम। धन्यवादाः। धन्यवादः। नेक्स्ट हेमावती शंकर भगिनी 61। पठामि महोदय। न सत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि छिन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः मोश्च ससजुषो रुः अवया श्वेतवाः पुरोडाश्च अहन रोसुपि। स्क्रोल् करोति वा महोदय? रोसुपि अम्नरूधरवरित्युभयथा छन्दसि भुवश्च महाव्याहृतेः वसुस्रंसुध्वं स्वनडुहान्दः तिप्यनस्तेः सिपि धातोरुर्वा दश्च र्वोरुपधाया दीर्घ इकः हलि च उपधायांच न बकुर्च्छुराम् अदसोसेर्दादुदो महा एत ईद्बहुवचने। अलं वा महोदय? अलम। धन्यवादाः। धन्यवादाः। नेक्स्ट अपराजिता, have you memorized? Mahodaya, I memorized 60. Mahodaya, I memorized 60. Okay. Then now from 81 you can chant. एत ईद् बहुवचने वाक्यस्य टे प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राजाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषड्वौषडावहानामादेः अग्नीत् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचने हेः निगृह्यानुयोगे च आम्रेडितं भर्त्सने अङ्गयुक्तं तिङाकाङ्क्षं विचार्यमाणानां पूर्वन्तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्ताभिपूजितयोः
चिदिति चोपमार्थे प्रयुज्यमाने तावदेव एतत् पूर्णं समापयतु। उपरि स्विदासीदिति च स्वरितमाम्रेडिते सूयासम्मतिकोपकुत्सनेषु क्षियाशीः प्रैषेषु तिङ्गाकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुता वै च इदुतौ एचो प्रगृह्य दूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्वावचि संहितायां पूर्वत्र अचिषो षढोर्न सत्त एत चिद् इत्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। Recited. इतोपि अभ्यासः करणीयः। महोदय नेक्स्ट सुब्बराव महोदय। नमस्कारः महोदय। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयपादः। पूर्वत्र सिद्धं सुप्स्वर संज्ञातुग्विदिषु कृति न मुने उदात्त स्वरितयोर्यणः स्वरितोनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ न लोपप्रातिपदिकां तस्य। थोड़ा स्क्रीन ओपन करना न हि संबुद्ध्योः मादुपधायाश्च मतोर्वो यवादिभ्यः जयः संज्ञायाम् आसंधि वदष्टि वच्चक्रीवत् कक्षी वद्रुमण् वच्चर्मण्वति उदान्वानुददौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुट् नादस्य कृपोरोलः उपसर्गस्यायतौ ग्रायङि अचिविभाषा परेश्च गाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धिच जलो जलि प्रस्वादङ्गात् इट ईटि स्को संयोगाद्योरन्ते च चोक्कुः। महोदय धन्यवादाः। सम्यक् उक्तम्। नमस्ते। नेक्स्ट रामकृष्ण महोदय। नमस्कारः। नमस्कारः। 31 होढः दादेर्धातोर्घः वाद्रुहमुहस्नुहस्निहां न होठः आहस्थः चभ्रश्च उरश्च भ्रव्य यजराजभ्राजच्छशांशः एकाचो बशो भषन्तस्य धूः दधस्तथोश्च झलाञ्जशोन्ते झषस्तथोर्धोधः षढोः कसि पदाभ्यान्निष्ठातो नः पूर्वस्य चदः संयोगादेरातो धातोर्यण्वतः लवादिभ्यः ओदितश्च क्षियो दीर्घात् श्यो स्पर्शे अंचो नपादाने दिवो विजिगीषायां निर्वाणो वाते शुशक्कः
पचो वः क्षायोमः प्रस्योन्यतरस्याम् अनुपसर्गात्लक्षीव तृशोल्लाखः नुदविदोन्दत्राघ्राह्लीभ्योऽन्यतरस्याम् नध्याख्याप्रूमूर्च्छिमदाम् वित्तो भोगप्रत्यययोः भित्तं शकलम् ऋणमाधमर्णे न सति निषत्तानुत्तप्रतोर्तसूर्तगूर्तानिच्छन्दसि धन्यवादः महोदय। नमस्कारः। धन्यवादः। सम्यक् उक्तं। जानकी राजाराम भगिनी। नमस्कारः महोदय। नमस्कारः। ऋणमाधमर्नि ओके न सत्त निषत्तानुत्त प्रतूर्त सूर्त गूर्थानि छन्दसि क्विन् प्रत्ययस्य कुहु न शेर्वा मोनो धातोः मोश्च ससजुषोरुः अवयाश्वेतवाः पुरोडाश्च अहं रोसुपे धरवरित्युभयथा छन्दसि भुवश्च महाव्याहृतेः वसुस्रंसु ध्वंस वनुहडान्दः वसुस्रंसु ध्वंस्वनहुडां दः तिप्यनस्तेः सिपिधातोरुर्वा दश्च ओरुपधाया दीर्घ इकः हलि च उपधायाञ्च नभकुर्चुराम् अदसोसेधार् दुधो महा एत ईद बहुवचने वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादेषु द्रे दूराधूते च है प्रयोगे हैहयोः गुरोरनृतो अनन्त्यस्याप्येकैकस्य प्राचाम् ओम अभ्याधाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषट् वौषडावहानामादेः अग्नीत् प्रेषणे परस्य च विभाषा पृष्ठ प्रतिवचने हे निगृह्यानुयोगे च आम्रेडितं भर्त्सने अंगयुक्तं तिङाकाङ्क्षं विचार्यमाणानां पूर्वन्तु भाषायां प्रतिश्रवणे च अनुधातं प्रश्नान्त अभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरि स्विधितासीदिति च स्वरितमाम्रेडिते सूयासम्मतिकोप कुत्सनेषु क्षियाशीष प्रैष्येषु तिङाकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुता वै च इदुथौ एचो प्रगृह्यास्याधूरादूते पूर्वस्यार्धस्यादुत्तरस्येधुतौ तयोर्यवावचि संहितायाम् पूर्वत्राचि षडो न सत्तैत ईच दित्यष्टौ इति पाणिनीय सूत्रपाठे अष्टमाध्यायस्य द्वितीयः पादः। नमस्ते महोदय। उत्तमं। नमस्कारः। सुजाता भगिनी। नमस्ते महोदय। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः पूर्वत्रासिद्धं न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति न मुने उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य नङि सम्बुद्ध्योः मादुपदायाश्च मतोर्वो यवादिभ्यः जयः संज्ञायाम्
आसन्दीवदष्टिवच्चक्रीवत्कक्षीवद्रुमण् उदन्वानुदधौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुट् नाद्घस्य कृपोरोलः उपसर्गस्यायतौ ग्रोयङि अचिविभाषा परेश्च गाङ्खयो। धन्यवादाः धन्यवादः। धन्यवादाः सम्यक् उक्तम्। अखिला भगिनी नमस्ते महोदय। नमस्कारः। अतिविभाषा परेश्च घाङ्कयोः संयोगान्तस्य लोपः रात्तस्य धित झलो झलि ह्रस्वादङ्गात् ईट इति कोस्संयोगाद्योरन्ते च चोक्तुः कोढः दादेर्धातोर्घः वाद्रुहमुहष्णुहष्णिहां न होधः आहस्थः गश्चभ्यश्च सृजमृज यजराजभ्याजक्षांशः एकाचो बशो भषन्तस्य स्धोः दधस्तथोश्च ढलाञ्जशोन्ते धशस्तथोर्धोधः षढोः कस्ति रदाभ्यान्निष्ठातो न पूर्वस्य तदः संयोगादेरातो धातोर्यण्वतः विवादिभ्यः मोदितश्च श्रियो दीर्घात् श्रियोस्पर्शे अंशोनपादाने दिवो विजिगीषायां निर्वाणो वाते शुशक्तः पचोगः क्षायोमः प्रत्योन्यत। धन्यवादाः। धन्यवादः। अनुराधा भगिनी नमस्कार आचार्य। निर्वातो वाते तत्र आरभ्यते वा? निर्वाणो वाते शुशक्कः पचो वः क्षायोमः प्रस्त्योन्यतरस्याम् अनुपसर्गात् फुल्लक्षीवकृशोल्लाघाः नुदविदोन्दत्राघ्नाह्रिभ्योऽन्यतरस्याम् नुदविदोन्दत्राघ्नाह्रिभ्योऽन्यतरस्याम् न ध्याख्याप्रूमूर्च्छिमदाम् वित्तो भोगप्रत्यययोः भित्तं शकलं ऋणमाधमर्णे न सत्तनिषत्तानुत्त प्रतूर्त सूर्त गूर्तानि छन्दसि क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः मोश्च ससजुषो रुः अवयाः श्वेतवाः पुरोडाश्च अहन्। अलम भगिनी अलम। धन्यवाद। शारदा भगिनी रो सुपी अम्नरूदर वरित्युभयधा छन्दसि भुवश्च महाव्याकृतेः वसुस्रंसुध्वंसन दुहां दः तिप्यनस्तेः सिपि दादोरुर्वा दश्च उपरि करोतु महोदय। उपदायां दश्च ओर् उपदाया दीर्घ इकः हनि च उपदायां च न भृगुर्चुराम् असदो सेर्धातु दोमः अदसो सेर्धातु दोमः अदसो सेर्धातु दोमः एद ईद् बहुवचने वाक्यस्य डे प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरनुदो
नन्द्यस्याप्येकैकस्य प्राचाम् ॐ अभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषट् वहानामादेः अग्नीत् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचनेः निगृह्यानुयोगे च आम्रेडिदं वत्सने अङ्गयुक्तं तिङ् आकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्दाभिपूजितयोः चिदिति चोपमार्धे प्रयुज्यमाने उपरि स्विदासीदिति च स्वरितमाम्रेडिदे सूयासम्मतिकोपकुत्सनेषु प्रैष्येषु तिङ् आकाङ्क्षम् अनन्तस्यापि प्रश्नाख्यानयोः प्लुतावैश्च इदुतौ एजो प्रगृह्यस्या दूराद्धूते पूर्वस्यार्धस्यात् उत्तरस्येदुतौ तयोर्व्यवचि संहितायां पूर्वत्र अजिषठोर् नसत्त एदईचित् इत्यष्टौ इति चिदित्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। धन्यवादः महोदय। श्रूयते वा? महोदय। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः। पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः। मतुवसोरुसम्बुद्धौ छन्दसि क्षम्यतां स्क्रीन् न दृश्यते। महोदय, स्क्रीन् न दृश्यते। एवं वा? इदानीं दृश्यते वा? आं दृश्यते। मतुवसोरुसम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा अतोटि नित्यम् अनुनासिकात् परोनुस्वारः समस्सुटि पुमः कय्यं परे नश्चव्यप्रशान् उभयथर्क्षु पुनः वदतु। दीर्घादटि समानपदे समानपादे नृन्पे स्वतवान् पायौ कानाम्रेडिते इदानीमेव श्रूयते विधानं।
सम्यक् ढोढे लोपः ढोढे लोपः ढोढे लोपः कुत्र अस्ति दृश्यते वा रोरि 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 खरवसानयोर्विसर्जनीयः करवसानयोर्विसर्जनीयः करवसानयोर्विसर्जनीयः रोसुपि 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 भो भगो अघो भो भगो अघो भो भगो अघो अपूर्वस्य योषि अपूर्वस्य योषि अपूर्वस्य योषि व्योर्लघुप्रयत्नतरः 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 काकटायनस्य शाकटायनस्य शाकटायनस्य लोपशाकल्यस्य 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 ओतोगार्ग्यस्य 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 ऊञ्चपदे उञ्चपदे उञ्चपदे हलिसर्वेषां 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 मोनुस्वारः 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 नश्चापदान्तस्य झलि नष्टापदान्तस्य झलि नश्चापदान्तस्य झलि मोराजिसमः क्वौ मोराजिसमः क्वौ मोराजिसमः क्वौ हेमपरे वा हेमपरे वा हेमपरे वा न परेणः न परेणः न परेणः नोः कुक्तुक्षरि नोः कुक्तुक्षरि नोः कुक्तुक्षरि दस्सिधुट् डस्सिधुट् डस्सिधुट् नश्च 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 शीतुक् शितुक् शितुक् नमो ह्रस्वादचि नमो ह्रस्वादचि नमो ह्रस्वादचि नमुन्नित्यं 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 माय उयो वो वा मय उञो वो वा मय उञो वो वा विसर्जनीयस्य सः विसर्जनीयस्य सः विसर्जनीयस्य सः शर्परे विसर्जनीयः शर्परे विसर्जनीयः शर्परे विसर्जनीयः वाशरि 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 कुप्वोः कप्वौ च कुप्वोः कहपौ च कुप्वोः कहपौ च सोपदादौ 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 इणशः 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 पुरसोर्गत्योः नमस्पुरसोर्गत्योः नमस्पुरसोर्गत्योः इदुदुपधस्य च प्रत्ययस्य इदुदुपधस्य च प्रत्ययस्य इदुदुपधस्य च प्रत्ययस्य तिरसोऽन्यतरस्यां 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 द्विस्त्रिचतुरिति द्विस्त्रिश्चतुरिति द्विस्त्रिश्चतुरिति कृत्वोऽर्थे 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 द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इषुसोः सामर्थ्ये इषुसोः सामर्थ्ये इषुसोः सामर्थ्ये नित्यं समासेनुत्तरपदस्थस्य नित्यं समासेनुत्तरपदस्थस्य नित्यं समासेनुत्तरपदस्थस्य अतः कृकमिकं सकुम्भ अतः कृकमिकं सकुम्भ अतः कृकमिकं सकुम्भ पात्रकुशाकर्णीषु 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 अनव्ययस्य
अनव्ययस्य अनव्ययस्य अधः कृकमि कंस कुम्भपात्र कुशाकर्णीष्वनव्ययस्य अतः कृकमि कंस कुम्भपात्र कुशाकर्णीष्वनव्ययस्य अतः कृकमि कंस कुम्भपात्र कुशाकर्णीष्वनव्ययस्य अधः शिरसि पदे अधः शिरसि पदे अधः शिरसि पदे कस्कादिषु च कस्कादिषु च छन्दसि वा प्राम्रेडितयोः छन्दसि वा प्राम्रेडितयोः छन्दसि वा प्राम्रेडितयोः कः करत् करति कः करत् करति कः करत् करति कृधि कृतेष्वनदितेः कृधि कृतेष्वनदितेः कृधि कृतेष्वनदितेः पञ्चम्याः एकनिमिषं पञ्चम्याः परावध्यर्थे पञ्चम्याः परावध्यर्थे पातौ च बहुलम् पातौ च बहुलम् षष्ट्याः षष्ट्याः पतिपुत्रपृष्ठपार पतिपुत्रपृष्ठपार पृष्ठपार महाप्राणपृष्ठपार पृष्ठपार पदपयस्पोषेषु पदपयस्पोषेषु इडाया वा इडाया वा अपदान्तस्य मूर्धन्यः अपदान्तस्य मूर्धन्यः सहेस्साडस्सः सहेस्साडस्सः इण्कोः इण्कोः नुं विसर्जनीय नुं विसर्जनीय शर्व्यवायेऽपि आदेशप्रत्यययोः आदेशप्रत्यययोः शासिवसि घसीनां च शासिवसि घसीनां च स्तौतिन्योरेव स्तौतिन्योरेव षण्यभ्यासात् षण्यभ्यासात् सस्विदि स्वदि सस्विदि स्वदि सहीनां सहीनां च प्राक्सितादड्व्यवायेऽपि प्राक्सितादड्व्यवायेऽपि स्थादिष्वभ्यासेन स्थादिष्वभ्यासेन चाभ्यासस्य उपसर्गात् सुनोति सुवति उपसर्गात् सुनोति सुवति व्यतिस्तौति स्यतिस्तौति स्तोभयतिस्था सेनयसेधसि च सेनयसेधसि च सञ्जस्वञ्जाम् सञ्जस्वञ्जाम् सदिरप्रतेः अम्बेः
स्तम्भेः स्तम्भेः अवाचालम्बना विदूर्ययोः अवाचालम्बना विदूर्ययोः अवाचालम्बना विदूर्ययोः वेश्चस्वनो भोजने वेश्चस्वनो भोजने वेश्चस्वनो भोजने परिनिविभ्य सेवसितसयसिवु परिनिविभ्यसेवसितसय परिनिविभ्यसेवसितसय शिवु सहसुट्स्तु स्वञ्जाम् शिवुसः सुष्टु स्वञ्जाम् शिवुसः सुष्टु स्वञ्जाम् शिवादीनां वा शिवादीनां वा अड्व्यवायेऽपि अड्व्यवायेऽपि अनुविपर्यभिनिभ्यः अनुविपर्यभिनिभ्यः स्यन्दतेरप्राणिषु स्यन्दतेरप्राणिषु वे स्कन्देरनिष्ठायाम् वेस्कन्देरनिष्ठायाम् परेश्च परेश्च परिस्कन्दः प्राच्यभरतेषु परिस्कन्दः प्राच्यभरतेषु स्फुरति स्फुलत्योः स्फुरति स्फुलत्योः निर्निविभ्यः निर्निविभ्यः वे स्कभ्नातेर्नित्यम् वेस्कभ्नातेर्नित्यम् इणशीध्वम् इणशीध्वम् लुङ्लिटान्धोङ्गात् लुङ्लिटां धोङ्गात् विभाषेटः विभाषेटः समासेऽङ्गुले सङ्गः समासेऽङ्गुले सङ्गः भीरोस्थानम् भीरोस्थानम् अग्नेस्तुत् स्तोम सोमाः अग्नेस्तुत्सोम ज्योतिरायुषस्तोमः ज्योतिरायुषस्तोमः मातृपितृभ्यां स्वसा मातृपितृभ्यां स्वसा मातुः पितृभ्याम् अन्यतरस्याम् मातुः पितुर्भ्यामन्यतरस्याम् अभिनिसस्तनः शब्दसंज्ञायाम् अभिनिसस्तनशब्दसंज्ञायाम् उपसर्गप्रादुर्भ्याम् अस्तिर्यच्परः अस्तिर्यच्परः सुविनिर्दुर्भ्यः सुविनिर्दुर्भ्यः सुपिसूति समाः सुपिसूति समाः निनदीभ्यां स्नातेः कौशले निनदीभ्यां स्नातेः कौशलेः इद्या कौशले अष्टे निनदीभ्यां स्नातेः कौशले
सूत्रं प्रतिष्णातं सूत्रं प्रतिष्णातं सूत्रं प्रतिष्णातं कपिष्ठलो गोत्रे कपिष्ठलो गोत्रे पृष्ठोग्रगामिनि पृष्ठोग्रगामिनि वृक्षासनयोर्विष्टरः वृक्षासनयोर्विष्टरः छन्दोनाम्नि च छन्दोनाम्नि च गवियुधिभ्यां स्थिरः गवियुधिभ्यां स्थिरः विकुशमिपरिभ्यस्थलम् विकुशमिपरिभ्यस्थलम् अम्बाम्बगो भूमि अम्बाम्बगो भूमि सव्यापद्वित्रि सव्यापद्वित्रि कुशे कुशङ्क्वङ्गु कुशे कुशङ्क्वङ्गु मञ्जिपुञ्जि परमे मञ्जिपुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्थः बर्हिर्दिव्यग्निभ्यस्तः सुषमादिषु च सुषामादिषु च सुषामादिषु च येति संज्ञायामगात् एति संज्ञायामगात् नक्षत्राद्वा नक्षत्राद्वा रस्वात्तादौ तद्धिते रस्वात्तादौ तद्धिते निसस्तपतौ अनासेवने निसस्तपतावनासेवने युष्मत् युष्मत् तत्ततक्षुः तत्ततक्षुः श्वन्तः पादम् श्वन्तः पादम् युष्मत्तत्ततक्षुष्वन्तः पादम् वस्तुतः तत्किं करणीयम् युष्मत्तत्ततक्षुष्वन्तः पादम् युष्मत्तत्ततक्षुष्वन्तः पादम् यजुष्ये केशाम् यजुष्ये केशाम् स्तुतस्तोमयोश्छन्दसि स्तुतस्तोमयोश्छन्दसि पूर्वपदात् सूयः सुयः तनोतेरनः सनोतेरनः सहेः पृतनर्ताभ्यां च सहेः पृतनर्ताभ्यां च नरपरसृपि नरपरसृपि स्पृशि स्पृहि सवनादीनां स्पृशि सवनादीनां सात्पदाद्योः सात्पदाद्योः पिचो यङि सिचो यङि सेधतेर्गतौ प्रतिस्तब्धनिस्तब्धौ च प्रतिस्तब्धनिस्तब्धौ च सोढः सोढः
स्तम्भुसिवुसहाञ्चङि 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 सुनोतेस्य सनोः सुनोतेस्य सनोः सुनोतेस्य सनोः सदेव परस्य लिटि सदैव परस्य लिटि सदैव परस्य लिटि. So in some of the books, this sutra will be Sadishvayof par Swadishvay. I think there is one more part to it. Sadishvanjoho. I will just tell you. परस्य लिटि इत्यस्ति. I think I have seen a different version in some book. 1 minute. I'm just seeing that book now. सदिष्वन्योः परस्य लिटि इति अस्ति महोदय. Shvanjoho, I think. स्वञ्जोः परस्य लिटि इति. So there is a Vartika called Sanjay Rupasankhyanam. Oh, because of that Vartika, it is getting added. Some people are adding it to the sutra. Okay. So we will take it. I think our audio person, I'll just put the audio. Sade parasya liti nivyabhibhyodvyavayev nivyabhibhyodvyavayev chandasi upadasya sauting matuva. So the audio is telling Sadev. We'll go with the audio. Sadev parasya liti is what audio is telling. We will see. I will clarify this in the next class. Sadev parasya liti. सदैव परस्य लिटि सदैव परस्य लिटि Nivyabhibhyodvyavaye निव्यभिभ्योर्द्व्यवाये va chandasi. वा छन्दसि. So matuvasorui chedupa ched matuvasorui chedudupadhasya मतुवसोरुञ्चेदिदुपधस्य मतु chedudupadhasya ched ekamisam tatra idupadasya 21 is what is the 21st sutra. Idudupadasya chedidu matuvasorui chedidupadhasya मतुवसोरुञ्चेदिदुपधस्य स्तौतिन्योर् भीरोर् ह्रस्वात्तादावेकोनविंशतिः ह्रस्वात्तादावेकोनविंशतिः. So ह्रस्वात्तादौ तद्धिते is the 101st sutra. After that 20 sutras are not completing. So only 19 sutras are there. So therefore ह्रस्वात्तादौ एकोनविंशतिः. After ह्रस्वात्तादौ you have ekonavimshati sutras, which is 19 sutras. Ekona is 1 less than 20, which is 19. Okay. Iti paniniya sutra pathe. इति पाणिनीय सूत्र पाठे अष्टमाध्याये तृतीयः पादः अष्टमाध्याये तृतीयः पादः. अस्तु धन्यवादाः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. लोकाः समस्ताः सुखिनो भवन्तु. धन्यवादाः. राम राम राम. धन्यवादः. राम राम. धन्यवादः महोदय. धन्यवादः. राम राम. धन्यवादः. शुभदिनं महोदय. राम राम.